त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। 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 त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम्
हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम्। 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 हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नवास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम्
हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम्। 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 हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान् यत्नमास्थाय दुःखक्षयकरो भव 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 त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् हनुमान्
हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम् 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 हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।